ॐ श्रीं श्रीं क्लीं ऐं अर्हं बं मं हं सं सं पं बं बं मं मं हं हं सं सं तं तं पं पं यं यं जीं जीं चुगि चुगि द्रां द्रां दीं दीं जावे जावे नमोस्ते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डे खण्डे जय जय दह दह पच पच पाचय पाचय। ॐ नमो अर्हं क्षं च्वी च्वी हं सं सं बं प प ख छां छीं छूं खे खैं छू छं छं छा च्वी ह्रां ह्रीं ह्रूं ह्रीं ह्रैं ह्रूं ह्रौं ह्रं ह्रा द्रां दीं दावे दावे नमोस्ते भगवते श्रीमते। खाता अस्माकं श्री आचार्य गुरुवर विद्यासागर जी महाराज एवं श्री आचार्य समय सागर जी महाराज एवं समस्त मुनि श्री राजकुमार जी जैन, समस्त परिवारजन श्री राजेंद्र कुमार जी जैन, समस्त परिवारजन एवं समस्त श्रावकगण श्रीरस्तु, वृद्धिरस्तु, तुष्टिरस्तु, पुष्टिरस्तु, कांतिरस्तु, कांतिरस्तु, कल्याणमस्तु स्वाहा। एवं अस्माकं समस्त श्रावकगण काल सिद्ध्यर्थ सर्वे निवारणा श्रीमद् भगवत् अहत सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं समस्त श्रावकगण श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बलाय ऐश्वर्य वृद्धिरस्तु, सद्धर्म सशिष्ट परशिष्ट वर्गाप्तिरस्तु ना। ओम श्री विष्णुताय श्री पद्मान पर्यक्षी अयंतो भगवंता सर्वज्ञ परम मंगल नाम देया। अस्माकं समस्त श्रावकगण यहामित्य सिद्धं सद्धर्म कार्येषु यहामित्य सिद्धं पृच्छन्तु ना। ओम नमो ते भगवते श्रीमते श्रीमद् भारत श्री शंकरा श्रीमद् रूपाय दिव्य तेजोमूर्ते प्रभामंडल मंडिताय द्वादशगण सहिताय अनंत सहिताय तमोषण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दूत रहताय चक्षुष्वर असिल गुरु संयुक्ताय परमेशी पवित्राय सम्यक समरूपे सिद्धाय बुद्धाय परमात्मना परमात्मने परम सुखाय त्रैलोक्यमयताय अनंत संसार चक्र परमर्दनाय अनंत ज्ञान दर्शन बीज सुखात्मदाय त्रैलोक्यवत्कराय सत्यज्ञानाय सत्यब्रह्मणे कुशल विनाशाय भाषीकरण शंकराय अजराय भगवाय। अस्माकं श्री आचार्य।